निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। करारविन्देन पदारविन्दं मुखारविन्दे विनिवेशयन्तं वटस्य पत्रस्य पुटे शयानं बालं मुकुन्दं मनसा स्मरामि। करारविन्देन पदारविन्दं मुखारविन्दे विनिवेशयन्तम्। वटस्य पत्रस्य पुटे शयानं बालं मुकुन्दं मनसा स्मरामि। श्रीकृष्ण गोविन्द हरे मुरारे, हे नाथ नारायण वासुदेव। श्रीकृष्ण गोविन्द हरे मुरारे, हे नाथ नारायण वासुदेव। जिह्वे पिबस्वामृतमेतदेव गोविन्द दामोदर माधवेति। करारविन्देन पदारविन्दं मुखारविन्दे विनिवेशयन्तं वटस्य पत्रस्य पुटे शयानं बालं मुकुन्दं मनसा स्मरामि। हरि ओम तत्सत्, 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 हरि ओम तत्सत्। महामंत्र है ये जपा कर, जपा कर, हे जपा कर, जपा कर, हरि ओम तत्सत्, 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 हरि ओम तत्सत्। आप सबों को प्रभु श्री कृष्ण अवतरणोत्सव जन्माष्टमी की हार्दिक शुभकामनाएं। प्रभु शिव की कृपा सबों पर बनी रहे। प्रभु विष्णु जी, हरि नारायण, प्रभु श्री कृष्ण सबों पर, पूरे विश्व पर अपनी दया दृष्टि बनाए रखे। आज ये ही मेरी प्रार्थना का उद्देश्य है। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु मा कश्चित् दुख भाग भवेत्। तो श्रीमद् भागवतम महापुराण में वर्णित भगवान के अवतरणोत्सव की जो कथा है उसे पढ़ने का मैं प्रयास करता हूँ। प्रभु श्री कृष्ण की कृपा बनी रहे, माता सरस्वती मुझे अपना आशीर्वाद दे। ओम नमो नारायणाय, ओम नमो नारायणाय, ओम नमो नारायणाय। नारायणं नमस्कृत्य नरं चैव नरोत्तमं। देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तापत्रयविनाशाय श्रीकृष्णाय वयं नुमः। जन्माद्यस्य यतोऽन्वयादितरतः चार्थे स्वभिज्ञः स्वराट् तेने ब्रह्महृदाय आदिकवये मोह्यन्ति यत् शूरयः। तेजो वारिमृदां यथा विनिमयो यत्र त्रिसर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि। वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम्। ॐ नमो नारायणाय, ॐ नमो नारायणाय, ॐ नमो नारायणाय, ॐ नमो भगवते वासुदेवाय, ॐ नमो भगवते वासुदेवाय, ॐ नमो भगवते वासुदेवाय। अथ श्रीमद्भागवतं महापुराणं दशमः स्कंधः। भगवान के द्वारा पृथ्वी को आश्वासन, देवकी वासुदेव का विवाह और कंस के द्वारा देवकी के 6 पुत्रों की हत्या। राजोवाच कथितो वंश विस्तारो भवता सोम सूर्ययोः राज्ञं चोभयवंश्यानां चरितं परमाद्भुतम्। यदोश्च धर्मशीलस्य नितरां मुनिसत्तमो तत्रांसेनावतीर्णस्य विष्णोर्वीर्याणि शंसनः। अवतीर्य यदोर्वंशे भगवान् भूतभावनः कृतवान् यानि विश्वात्मा तानि नो वद विस्तरात्। निवृत्ततर्षे रूपगीयमानाद् भवेदश्रोत्रमनोभिरामात् क उत्तमश्लोकगुणानुवादात् पुमान् विरज्येत विना पशुघ्नात्। पितामहा मे समरे मरञ्जये देवव्रताद्यातिरथैस्तिमिङ्गलैः दुरत्ययं कौरवसैन्यसागरं कृत्वा तरन्वत्सपदं स्म यत्प्लवाः। द्रोण्यस्त्र विप्लोष्टमिदं मदङ्गं सन्तानबीजं कुरु पाण्डवानां जुगोपकुक्षिं गत आत्तचक्रो मातुश्च मे यः शरणं गतायाः। वीर्याणि तस्याखिलदेहभाजाम् अन्तर्वहि पुरुषकालरूपैः प्रयच्छतो मृत्युमुदामृतं च माया मनुष्यस्य वदस्व विद्वन्। रोहिण्यास्तनयः प्रोक्तो रामः शङ्कर्षणस्त्वया देवक्या गर्भसम्बन्धः कुतो देहं तरङ्गिणाम्। कस्मान् मुकुन्दो भगवान् पितुर्गेहाद्व्रजं गतः क्व वासं ज्ञातिभिः सार्धं कृतवान् सात्वतां पतिः। व्रजे वसन् किं करोन्मधुपोर्या च केशवः भ्रातरं चावधीत कंसं मातुरद्धातर्हणम्। देहं मानुषमाश्रित्य कति वर्षाणि वृष्णिभिः यदुपुर्या सहावात्सीत् पतन्यः कस्य भवन् प्रभो। एतदन्यच्च सर्वं मे मुने कृष्ण विचेष्टितं वक्तुमर्हसि सर्वज्ञ श्रद्धानाय विस्तृतं। नैषाति दुःखः क्षुण्मां त्यक्तोदपि बाधते पिबन्तं त्वन्मुखाम्भोजच्युतं हरिकथामृतम्। श्रुत्वाच एवं निशम्य भृगुनन्दन साधुवादं वैयासकेश भगवानथ विष्णुरातं प्रत्यर्च कृष्णचरितं कलिकल्म संघ्नं व्याहर्तुमारभत भागवत प्रधानः। श्रीशुकवाच सम्यगव्यवासिता बुद्धिस्तव राजर्षि सत्तमो वासुदेव कथायां ते यज्जाता नैष्टिकी रतिः। वासुदेव कथा प्रश्नः प्रोरुषां स्त्रीन् पुनातिः वक्तारं पृच्छकं श्रोतृंस्तद् पादसलिलं यया। भूमिर्दृप्त नृपव्याजैर्दैत्यानीकसायतायुते आक्रान्ता भूरिभारेण ब्रह्माणं शरणं ययो। गोर्भूत्वा श्रोमुखी खिन्ना क्रदन्ति करुणं विभो उपस्थितान्तिके तस्मै व्यसनं स्वमवोचत। ब्रह्मा तदुपदार्यार्थ सह देवैस्तया सह जगाम सत्रिनयनस्थिरं क्षीरपयोनिधे। तत्र गत्वा जगन्नाथं देवदेवं वृषाकपिं पुरुषं पुरुषसूक्तेन उपतस्थे समाहितः। गिरं समाधो गगने समीरितां निशम्य वेधास्त्रिदशानुवाचः। गां पौरुषिं मे शृणु मातरा पुनः विधीयतामासु तथैव माचिरम्। पुरैव पुंसावधृतो धराज्वरो भवद्भिरंसैर्यदुषोपजन्यतां स यावदुर्व्या भरमेश्वरेश्वरः स्वकालशक्त्या क्षपयंश्चरेद्भुवि। वसुदेव गृहे साक्षात् भगवान् पुरुषः परः जनिष्यते तत्प्रियार्थं सम्भवन्तु सुरस्त्रियः। वासुदेव कलान्तः वासुदेव कलानन्तः सहस्रवदनः स्वराट् अग्रतो भविता देवो हरे प्रियचिकीर्षया। विष्णोर्माया भगवती यया सम्मोहितं जगत् आदिष्टा प्रभूनांशेन कार्यार्थे संभविष्यति। श्रीशुकवाच इत्यादिश्यमरगणान् प्रजापतिपतिर्विभुः अश्वस्य च महिंगिर्भिः स्वधाम परमं ययो। शूरसेनो यदुपतिर्मथुरां वसन् पुरीं मथुरां चोरसेनांश्च विषयान् बुभुजे पुराम्। राजधानी ततः साभूत् सर्वयादव भूभुजां मथुरा भगवान् यत्र नित्यं संनिहितो हरिः। तस्यां तु कर्हिचिच्छैर्वसुदेवः कृतोद्वः देवक्या सूर्यया सार्धं प्रयाणे रथमारुहत। उग्रसेन सुतः कंसः स्वसुः प्रियचिकीर्षया रश्मीन् हयानां जग्राह रक्मै रथशतैर्वृता। चतुशतं परिवरहं गजानां हेममालिनाम् अश्वानां युतं सार्धं रथानां च त्रिषट्शतम्। दासीनां सुकुमारीणां द्वेषते समलंकृते दुहित्रे देवकः प्रादात् याने दोहित्रिवत्सलः। शङ्खतूर्यमृदङ्गाश्च नेदुर्दुन्दुभयः समं प्रयाण प्रक्रमे तावद् वरवध्वोषु मङ्गलम्। पथि प्रगृह्णं कंसं मा भाष्याः शरीरवाक् अस्या स्वात्माष्टमो गर्भे हन्तायां वहसे बुधः। इत्युक्तः सखलः पापो भोजानां कुलपांसनः भगिनीं हन्तुमारब्धः खड्गपाणि कचिग्रहीत्। तं जुगुप्सितकर्माणां नृशंसं निरपत्रपं वसुदेवो महाभाग उवाच परिसन्त्वयन्। वसुदेव उवाच श्लाघनीय गुणः शूरैर्भवान् भोज यशस्करः स्वकथं भगिनी हन्यात् स्त्रियमुद्वाह पर्वणि। मृत्युर्जन्मवतां वीरो देहेन सह जायते अद्य वाब्दशतां ते वा मृत्युर्वै प्राणिनां ध्रुवः। देहे पञ्चत्वमापन्ने देही कर्मानुगो वशः देहान्तरमनुप्राप्य प्राक्तनं त्यजते वपुः। व्रजं तिष्ठन् पदैकेनो यथैवैकेन गच्छति यथा त्रेण जलूकैवं देही कर्मगतिं गतः। स्वप्ने यथा पश्यति देहमीदृशं मनोरथेनाभिनिविष्टचेतनः दृष्टश्रुताभ्यां मनसानुचिन्तयन् प्रपद्यते तत् किमपि ह्यपस्मृतिः। यतो यतो धावति देवचोदितं मनो विकारात्मकमाप पञ्चसु गुणेषु मायाचरितेषु देह्यसो प्रपद्यमानः सह तेन जायते। ज्योतिर्यथोदकपार्थिवेष्वदः समीरवेगानुगतं विभाव्यते एवं स्वमाया रचिते स्वसोपमान् गुणेषु रागानुगतो विमुह्यते। तस्मान्न कस्यचिद् द्रोहमाचरेत् स तथाविधः आत्मानः क्षेममन्वीक्षन् द्रोग्धुर्वै परतो भयम्। एषा तवानुजा बाला कृपणा पुत्रिकोपमा हन्तुं नार्हसि कल्याणि मिमां त्वां दीनवत्सलः। श्रीशुकुवाच एवं स सामभिर्देवैर्ध्यमानोऽपि दारुणः नोऽन्यवर्तत कौरव्य पुरुषादाननुव्रतः। निर्बन्धं तस्य तं ज्ञात्वा विचिन्त्यानकन्दुदुन्दुभिः प्राप्तं कालं प्रति व्योढुमिदं तत्रान्वपद्यत। मृत्युर्बुद्धिमतापोह्यो यावद्बुद्धिबलोदयं यद्यशो नो निवर्तेतो नापराधोऽस्ति देहिनः। प्रदाय मृत्यवे पुत्रान् मोचये कृपणामिमां सुता मे यदि जायेरन् मृत्युर्वा नो म्रियेत चेत्। विपर्ययो वा किं न स्यात् गतिर्धातुर्दुरत्यया उपस्थितो निवर्तेत निवृत्तः पुनरापयेत्। अग्नेर्यथा दारुवियोगयोगयो दृष्टतोऽन्यत्र निमित्तमस्ति एवं हि जानोरपि दुर्विभाव्यः शरीरसंयोगवियोगहेतुः। एवं विमृश्य तं पापं यावदात्मनिदर्शनं पूजयामास वै शैरिर्बहुमानपुरःसरम्। प्रसन्नवदनां भोजो निसृशं निरपत्रपं मनसा दूरमानेन विहसन्निदमब्रवीत्। वसुदेव उवाच न ह्यस्यास्ते भयं सौम्यो यद्वागाह शरीरिणि पुत्रान् समर्पयिष्येष्या यतस्ते भयमुत्थितम्। श्रीशुकवाच स्वसुरवधान्विवृते कंसस्त्वाक्यशारवित् वसुदेवोऽपि तं प्रीतः प्रशस्य प्राविशद्गृहम्। अथ काल उपावृत्ते देवकी सर्वदेवता। पुत्रान् प्रसूषुवे चाष्टो कन्यां चैवानुवत्सरम्। कीर्तिमन्तं प्रथमजं कंसायानकदुन्दुभिः अर्पयामास कृच्छ्रेण स्वनृतादतिविह्वलः। किं दोषहं नु साधूनां विदुषां किमपेक्षितं किं कार्यं कदर्याणां दुस्त्यजं किं घृतात्मनां। दृष्ट्वा समत्वं तच्छौरेः सत्ये चैव व्यवस्थितं कंसस्तुष्टमना राजन् प्रहसन्निदमब्रवीत्। प्रतियातु कुमारोऽयं नो ह्यस्मादस्ति मे भयम् अष्टमाद युवयोगर्भा मृत्यो मे विहितः किल। तथेति श्रुतमादाय ययावानकदुन्दुभिः नाभ्यनन्दत्तद्वाक्यं शतो जीविजितात्मनः। नन्दाद्या ये व्रजे गोपा यश्चामीशां च योषितः वृष्णयो वसुदेवाद्या देवक्याद्या यदुस्त्रियः। सर्वे वै देवता प्राया उभयोरपि भारत ज्ञातयो बन्धुसुहृदो ये च कंसमनुव्रताः। एतत् कंसाय भगवांसं शंसाभ्येत्य नारदः भूमेर्भारायमानानां दैत्यानां च वधोद्यमम्। ऋषेर्विनिर्गमे कंसो यद्वन्मत्वा सुरानिति देवक्या गर्भसम्भूतं विष्णुं च स्ववधं प्रति। देवकीं वसुदेवं च निगृह्य निगडे गृहे जातं जातमहन् पुत्रं तयोरजनशङ्कया। मातरं पितरं भ्रातॄन् सर्वाश्च सुहृदस्तथा ग्रन्थे सोत्रिपो लुब्ध्वा राजानः प्रायसो भुवि। आत्मानमिह संजातं जानान् प्रागविष्णुना हतं महासुरं कालिनेमि यदुभिः सव्यरुध्यत। उग्रसेनं च पितरं उग्रसेनं च पितरं यदुभोजान्धकाधिपं स्वयं निगृह्य बभुजे शूरसेनान् महाबलाः। श्रीमन्नारायण नारायण नारायण श्रीमन्नारायण नारायण नारायण श्रीमन्नारायण नारायण नारायण श्रीमन् नारायण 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 श्रीमन्नारायण नारायण नारायण श्रीमन्नारायण नारायण नारायण श्रीमन्नारायण नारायण नारायण श्रीमन् नारायण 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 श्रीमन्नारायण नारायण नारायण श्रीमन्नारायण नारायण नारायण। अभी हम सबों ने ये सुना कि देवकी वसुदेव जी के साथ ससुराल को जा रहे थे और कंस उनके सारथी बने हुए थे और वही रथ को चला रहे थे। और उसी समय ये भविष्यवाणी होती है कि तुम जिसके सारथी बने हो उसी का जो आठवां पुत्र होगा वह तुम्हारे मृत्यु का कारण होगा। और इतना सुनते ही वह कुपित हो उठता है। कंस तो क्रूर था ही, और वह उसी समय पर देवकी को मारने को तैयार हो जाता है। वसुदेव जी के काफ़ी समझाने पर, वसुदेव जी के प्रार्थना करने पर, अंत में इस शर्त पर कि इनका जो भी पुत्र होगा उसे सर्वप्रथम आपके यहाँ ले जा करके मैं दे दूँगा, कंस ने उन्हें कारागार में डाल दिया। और आप सभी के मैसेज को ना मैं पढ़ पा रहा हूँ ना जवाब दे पा रहा हूँ, इसके लिए क्षमा प्रार्थी हूँ। आप सभी जो भी सुन रहे हैं सबों पर प्रभु की कृपा बनी रहे। श्री कृष्ण गोविंद हरे मुरारे, हे नाथ नारायण वासुदेव। श्री कृष्ण गोविंद हरे मुरारे, हे नाथ नारायण वासुदेव का जप होते रहना चाहिए। अथ श्रीमद्भागवतम अथ दशम स्कंध अथ द्वितीयोध्यायः। भगवान का गर्भ प्रवेश और देवताओं द्वारा गर्भ स्तुति। श्री शुक उवाच प्रलम्बक चानूरतृणावर्तमहाशने मुष्टिकारिष्ट द्विविध पूतना केशिधेनुके अन्यैश्चासुरभूपाले वानभौमादिभिर्युतः यदूनां कदनं चक्रे बलिमागधसंश्रयः। ते पीडिता निविविशुः कुरु पञ्चालकेकयान् शाल्वान् विदर्भान् निषधान् विदेहान् कौशलानपि। एके तमनुरुन्धाना ज्ञातयः पर्युपासते हतेषु षट्सु बालेषु दैवक्या औग्रसेनिनाम्। सप्तमो वैष्णवं धाम यमनन्तं प्रचक्षते गर्भो बभूव दैवक्या हर्षशोकविवर्धनः। भगवानपि विश्वात्मा विदित्वा कंसजं भयं यदूनां निजनाथानां योगमायां समादिशत। गच्छ देवी व्रजं भद्रे गोपगोभिरलङ्कृतं रोहिणी वसुदेवस्य भार्यास्ते नन्दगोकुले। अन्याश्च कंससंभिन्ना विविरेषु वसन्ति देवक्या जठरे गर्भं शेषाख्यं धाम मामकम्। तत्सन्निकृष्य रोहिण्यां उदरे सन्निवेशय अथाहमंसभागेन देवक्याः पुत्रतां शुभे प्राप्स्यामि त्वं यशोदायां नन्दपत्न्यां भविष्यसि। अर्चिष्यन्ति मनुष्यत्वां सर्वकामवरेश्वरीं धूपोपहारबलिभिः सर्वकामवरप्रदाम्। नामधेयानि कुर्वन्ति स्थानानि च नराभुवि दुर्गेति भद्रकालीति विजया वैष्णवीति च। कुमुदा चंडिका कृष्णा माधवी कन्यकेति च माया नारायणी शानी शारदेत्यम्बिकेति च। गर्भसंकर्षणात्तं वै प्राहो शङ्कर्षणं भुवि रामेति लोकरमणाद् बलं बलवदुच्छ्रयात्। सन्दिष्टैवं भगवता तथेत्योमिति तद्वचः प्रतिगृह्य परिक्रम्य गाङ्गता तद् यथा करोत्। गर्भे प्रणीते दैवक्या रोहिणीं योगनिद्रया अहो विस्रंसितो गर्भो इति पौरा विचुक्रशुः। भगवानपि विश्वात्मा भक्तानां भयङ्करः आविशेषांश भागेन मनः आनकन्दुभे सबिभ्रत पौरुषं धाम भ्राजमानो यथा रविः दुरासतोऽति दुर्वर्गर्षो भूतानां सम्बभूवः। तथो जगन्मङ्गलमच्युताशं समाहितं शूरसुतेन देवी। दधार सर्वात्मकमात्मभूतं काष्ठा यथानन्दकरं मनस्तः। सा देवकी सर्वजगन्निवास निवासभूता नितरां नरेजे। भोजेन्द्रगेहेऽग्निशिखेव रुद्या सरस्वती ज्ञानखले यथा सती। तां वीक्ष्य कंसः प्रभयाजितं तरां विरोचयन्तीं भवनं शुचिस्मिताम्। आहैष मे प्राणहरो हरिर्गुहां ध्रुवं श्रितो यन्न पुरेयमीदृशे। किमद्यतास्मिन् करणीयमासु मे यदर्थतन्त्रो न विहन्ति विक्रमं। स्त्रिया श्वशुर्गुरुमत्यावधोऽयं यशः श्रेयं हन्त्यनुकालमायो। स एष जीवन खलु सम्परेतो वर्तेत योऽत्यन्तनृशंसितेन। देहे मृते तं मनुजा शपन्ति गन्ता तमोऽन्धं तनुमानिनो ध्रुवम्। इति घोरतमाद्भवात् सन्निवृत्तः स्वयं प्रभो आस्ते प्रतिङ्क्षस्तजन्मो हरेर्वोरानुबन्धकृत। आसीनः संविशं तिष्ठन् भुञ्जानः पर्यटन् महीं चिन्तयानो हृषीकेशं पश्यत तन्मयं जगत्। ब्रह्मा भवश्च तैत्रत्य मुनिभिर्नारदादिभिः देवैः सानुचरैः साकं गिरिभिर्विरशनमैडयन्। सत्यव्रतं सत्यपरं त्रिसत्यं सत्यस्य योनिं निहितं च सत्ये। सत्यस्य सत्यमृतसत्यनेत्रं सत्यात्मकं त्वं शरणं प्रपन्नाः। एकायनोऽसौ द्विफलस्त्रिमूलः चतुरशः पञ्चविधः षडात्मा सप्तत्वगष्टविटपो नवाक्षो दशजदिद्विखगो यादिवृक्षः। त्वमेक एवास्य शतः प्रसूतिस्तवं सन्निधानं त्वमनुग्रहश्च। त्वन्मायया संवृतचेतसस्वतां पश्यन्ति नाना विपश्चितो ये। बिभर्षि रूपाण्यवबोध आत्मा क्षेमाय लोकस्य चराचरस्य स्वत्वोपपन्नानि सुखावहानि शतां भद्राणि मुहुखलानाम्। त्वय्यम्बुजाक्षाखिलसत्त्वधाम्नि समाधिनावेशितचेतसैके त्वत्पादपोतेन महत्कृतेन कुर्वन्ति गोवत् शपदं भवाब्धिम्। स्वयं समुत्तीर्य सुदुस्तुरं द्युमन् भवार्णवं भीममदभ्रसौहृदा भवत्पदाम्बोरुहनावमत्र ते निधाय याता सदनुग्रहो भवान्। ये नेरविन्दाक्षविमुक्तमानिनः त्वय्यस्तभावादविशुद्धबुद्धयः आरुह्य कृच्छेन परं पदं ततः पतन्त्यधोनादृतयोष्मदङ्घ्रयः। तथा न ते माधव तावका क्वचित् भ्रशन्ति मार्गात् त्वयि बुद्धसौहृदा त्वयाभिगुप्ता विचरन्ति निर्भया विनायकानि कपमूर्धसु प्रभो। सत्वं विशुद्धं श्रयते भवानस्थितो शरीरिणां श्रेय उपायनं वपुः। वेदक्रियायोगतपः समाधिभिस्तवार्हणं येन जनः समीहते। सत्वं न चेद्धातरिदं निजं भवेत्। विज्ञानमज्ञानभिदापमार्जनम् गुणप्रकाशैरनुमीयते भवान् प्रकाशते यस्य च येन वा गुणः। नो नाम रूपे गुणकजन्म कर्मभिः निरूपितव्ये तव तस्य साक्षिणः। मनोवचोभ्यामनुमेयवर्त्मनो देवक्रियायां प्रतियन्त्यथापि। शृण्वन् गृणन् संस्मरयन् सचिन्तयन् नामानि रूपाणि च मङ्गलानि ते। क्रियासु यत्त्वश्चरणारविन्दयो आविष्टचेता न भवाय कल्पते। दृष्ट्या हरेस्या भवतः पदो भुवो भारोपनीतस्तिव जन्मने सुतः। दृष्ट्याङ्कितां त्वत्पादकै सुशोभनैर्द्रक्ष्यामगाङ्ग्द्यं न तवानुकम्पिताम्। न ते भवस्येष भवस्य कारणम्, न ते भवस्येष भवस्य कारणं विना विनोदं वत तर्कयामहे। भवो निरोधस्थितिरप्यविद्यया कृता यतस्त्वय्यभयाश्रयात्मनि। मतस्यास्वकच्छ नृपकच्छप नृसिंहवराहंसः राजन्यविप्रविबुधेषु कृतावतारः। त्वं पाशिनस्त्रिभुवनं च यथाधुनेश भारं भुवो हर यदुत्तमवन्दनं ते। दिष्ट्याम्बते कोक्षिगतः परः पुमां, दिष्ट्याम्बते कोक्षिगतः परः पुमां लङ्क्षेण साक्षाद् भगवान् भवाय नः। मा भूत् भयं भोजपतेर्मुमूर्षेर्गोप्ता यदूनां भविता तवात्मजः। श्रीशुकुवाच इत्यभृष्टय पुरुषं यद्रूपमनिदं यथा ब्रह्मेशानो पुरोधाय देवाः प्रतीयुयुर्दिवम्। श्रीमन्नारायण नारायण नारायण श्रीमन्नारायण नारायण नारायण श्रीमन् नारायण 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 श्रीमन्नारायण नारायण नारायण श्रीमन् नारायण। प्रभु श्री कृष्ण माँ के देवकी के गर्भ में आ चुके हैं। सभी देवता लोग उनको गर्भ में ही प्रार्थना कर रहे हैं और हम सभी अभी उनको ध्यान में रखते हुए श्रीमन्नारायण नारायण नारायण मजुमन्नारायण नारायण नारायण श्रीमन् नारायण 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 श्रीमन्नारायण नारायण नारायण श्रीमन्नारायण नारायण नारायण श्रीमन्नारायण नारायण नारायण श्रीमन् नारायण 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 श्रीमन्नारायण नारायण नारायण। श्री कृष्ण गोविंद हरे मुरारे हे नाथ नारायण वासुदेव। श्री कृष्ण गोविंद हरे मुरारे हे नाथ नारायण वासुदेव। श्री कृष्ण गोविंद हरे मुरारे। नारायण वासुदेव। श्री कृष्ण गोविंद हरे मुरारे, हे नाथ नारायण वासुदेव। हे नाथ नारायण वासुदेव, हे नाथ नारायण वासुदेव। श्री कृष्ण गोविंद हरे मुरारे, हे नाथ नारायण वासुदेव। भज भज राधे कृष्ण गोविंदम, भज राधे कृष्ण गोविंदम, भज राधे राधे गोविंदम, गोविंदम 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 भज गोविंदम। भज गिरिवरधारी गोविंदम, भज गिर। हमें भावना ये रखनी है कि प्रभु श्री कृष्ण अब अवतरित होने वाले हैं और वो तो सर्वव्यापी हैं, सर्व समदर्शी हैं, सर्वकालीन हैं। फिर भी एक भावनात्मक रूप से हमें ये भावना में रखनी है। और भज गोविंदम गोविंदम भज गोविंदम, भज राधे राधे गोविंदम, भज राधे कृष्ण गोविंदम, भज राधे कृष्ण गोविंदम, भज राधे राधे गोविंदम, गोविंदम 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 भज गोविंदम, भज गिरिवरधारी गोविंदम, भज गिरिवरधारी गोविंदम, भज हृदय बिहारी गोविंदम, भज हृदय बिहारी गोविंदम, भज मुरलीधारी गोविंदम, गोविंदम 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 भज गोविंदम, गोविंदम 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 भज गोविंदम, भज हरे मुरारे गोविंदम, भज हरे मुरारे गोविंदम, भज कृष्ण दुलारे गोविंदम, भज कृष्ण प्यारे गोविंदम, भज नंद दुलारे गोविंदम, गोविंदम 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 भज गोविंदम, गोविंदम भज गोविंदम, भज नयन के तारे गोविंदम, भज नयन के तारे गोविंदम, भज भव दुख भंजन गोविंदम, भज भव दुख भंजन गोविंदम, भज धेनु चरैया गोविंदम, भज धेनु चरैया गोविंदम, गोविंदम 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 भज गोविंदम, गोविंदम भज गोविंदम, गोविंदम भज गोविंदम।